धेमातृणस्पदः कुक्षौतो सागरः सर्वे सप्तद्वीपवसुन्धरः ऋग्वेदो यजुर्वेदो सामवेदो अथर्वणः अङ्गेत सहितः सर्व कलशां समाश्रिताः आयान्तु देवपूजार्थं सर्वदुरितक्षयकारकाः ओम यश्रुतिः प्रयतो भूत्वा जुहोयाधार्जवन्महं श्रियः पञ्चदश श्रीकामस्तततं जपेदे आनन्दकर्दमचैव चिक्लेद इति विश्रुताः ऋषयस्ते त्रयः पुत्रस्वं स्वयं श्रीदेवी देवताः पद्मासने पद्मभूरो पद्माक्षी पद्मसम्भवेत् त्वां मां पद्माक्षी येन सौख्यं लभाम्यहम् अश्वदाये च गोदाये धनधाये महाधनेत् धनं मे कृषतां देवी सर्वकामार्थसिद्धयेत् पुत्रपौत्रधनं धान्यम् हस्तश्वाजाभिगोरदं प्रजानां भवसि मातः आयुष्मन्तं करोतु मां चन्द्रसूर्याग्निसर्वाभां श्रीमहालक्ष्मीर्मुपास्महे धनमग्निर्धनं वायुर्धनं सूर्योर्धनं वसुः धनमिन्द्रो बृहस्पतिर्वरुणं धनमस्कुते वैनते सोमं पिबुरुद्रः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनीः न क्रोधो न तमाश्चर्यं न लोभो नाशुभामतिः भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जपेत्सुतः वर्षं तते विभावरधिवो अभ्रस्य विद्युतः रोहन्तु सर्वबीजान्यव ब्रह्मदिशोभिः पद्मप्रिय पद्मनि पद्मास्ते पद्मालय पद्मधरायिताक्षीं विश्वप्रिय विष्णुवरोनकोरे त्वत्पादपद्मं मयि सनिधस्वाहा या सा पद्मासनस्ता विपुलकटितटि पद्मवत्रायिताक्षीं गम्भीरावर्तनाभिः स्तनभरणमितशुभ्रवस्तोतरीयः लक्ष्मीदेवेङ्गैगनकचितैः स्नापिता हेमकुम्भैः नित्यं सा पद्महस्ता मम वशतगृहे सर्वमाङ्गल्ययुक्ताः लक्ष्मीं क्षीरसमुद्धराजतनयां श्रीरङ्गदामेश्वरीं दाशे बोधसमस्तदेववनितां लोकैकदीपाङ्कुरां श्रीमन्मन्धराक्षलब्धे भो ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां शुद्धलक्ष्मी मोक्षलक्ष्मी जयलक्ष्मी सरस्वती श्रीलक्ष्मी लक्ष्मीश्वरसन्नमवसर्वदां वरां कुशोपासमभीति मुद्रां करेव हन्तीं कमलासनस्तां बालार्ककोटिः प्रतिभां त्रिनेत्रां वजेहमम्भां जगदीश्वरीं त्वां सर्वमङ्गलमाङ्गल्ये शुभे सर्वार्थसाधके शरण्ये त्र्यम्बके देवी नारायणी नमोस्तुते ओं श्रीमहागणाधिपतये नमः परादिष्टा जपे विनियोगः ओं गणानां त्वां गणपतिं भवामहे कविं कवीनामुपवस्त्रवस्त्रवं ज्येष्ठराजं ब्राह्मणं ब्राह्मणस्पदः आनस्वन्नोदरेशेददानं साङ्गं सायुधं सुवाहनं सुभक्तिपत्निपुत्र परिवारक्षमेतं गणपतिं लोकपालक मावाहयामि प्रामष्टा जपे विनियोगः आपोहिष्टामयोगवः स्थानवोज्झेदानः महेरणाय सक्षुरे यो वत्सिवतमारसनः तस्य भाजेते हनः श्रुतिरवमातरः तस्मादारङ्गमावाः यस्य क्षाय जन्मद आपोतनियता जनः हरिः वामस्य श्रीदेवताभ्यो नमः ओम ध्रुवन्ते राजावरुण ध्रुवन्ते वो बृहस्पतिः ध्रुवन्त इन्द्रक्षाक्षराष्ट्रं धारयतां ध्रुवन् ओं श्रीमहागणाधिपतये नमः अक्षतलो రెండు కలసం वां ध्यायामि ध्यानं समर्पयामि आवाहयामि आवाहनं समर्पयामि रत्नसिंहासनं समर्पयामि पादयोः पाद्यं समर्पयामि पादयोः पाद्यं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि मुखे आचमनीयं समर्पयामि शुद्धोदक स्नानं समर्पयामि वस्त्रान् धारयामि वस्त्रान्धारयामि यज्ञोपवीतं समर्पयामि यज्ञोपवीताब्दे वोद्भवपण्डरं समर्पयामि वोद्भवपण्डरानन्तरं सुगन्धपरिमलगन्धं धारयामि गन्धश्रोपरे अलङ्करणार्थम् आभरणं समर्पयामि आभरणाब्दे अक्षताचूर्णानन्तरं समर्पयामि अक्षत पुष्पाचूर्णानन्तरं समर्पयामि ओं श्रीमहागणाधिपतये नमः ओं श्रीमहागणाधिपतये नमः ओं भयंचदाभावदेवदेवताभ्यो नमः ओं सुमगक्षेकदन्तिक्षोभकृकपिलोकजकर्णकः लम्बोदरश्च विकटो विघ्नराजोगणाधिपः धूमकेतुगणाध्यक्ष पालचन्द्रो गजाननः वक्रतुण्डशूर्पकर्ण हेरम्बस्कन्दपूर्वजः षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशनिर्गमे ततः सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते ओं श्रीमहागणाधिपतये नमः अथाङ्गपूजः ओं ध्यायस्य गणेशाय नमः पादौ पूजयामि ओं एकदन्ताय नमः गुल्फौ पूजयामि ओं शूर्पकर्णाय नमः जानुनी पूजयामि।